ओम श्री परमात्मने नमः। गीताभ्यासे 13-24 ध्यानेनात्मनि पश्यन्ति। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना। पदच्छेदे ध्यानेन आत्मनि पश्यन्ति केचित् आत्मानम् आत्मना। अन्ये सांख्येन योगेन कर्मयोगेन चापरे। पदच्छेदे अन्ये सांख्येन योगेन कर्मयोगेन च अपरे. वाक्यांशशः विश्लेषण. I have the columns here. अनुक्रमाङ्कः कर्तृपदीयाः कर्मपदीयाः अन्ये सुबन्ताः विधेयाः अव्ययानि कृदन्ताः तिङन्ताः. केचित् आत्मानम् आत्मना आत्मनि ध्यानेन पश्यन्ति. अन्ये आत्मानम् आत्मना आत्मनि सांख्येन योगेन पश्यन्ति. अपरे आत्मानम् आत्मना आत्मनि कर्मयोगेन च पश्यन्ति. अन्वयशः शब्दाभ्यासः. केचित् आत्मना आत्मानम् आत्मनि ध्यानेन पश्यन्ति. केचित् सम के प्लस चित्. के किम सर्वनाम अत्र पुल्लिंगम प्रथमा बहुवचनम्. आत्मना आत्मन सेल्फ सोल पुल्लिंगम तृतीया एकवचनम्. आत्मानम् आत्मन सेल्फ सोल पुल्लिंगम द्वितीया एकवचनम्. आत्मनि आत्मन सेल्फ सोल पुल्लिंगम सप्तमी एकवचनम्. ध्यानेन ध्यान मेडिटेशन नपुंसकलिंगम तृतीया एकवचनम्. पश्यन्ति दृश् धातोः लटि प्रथमपुरुषः बहुवचनम्. दृश् दृशेर् प्रेक्षणे. टू सी टू लुक भ्वादिः प्रथमगणीयः परस्मैपदी सकर्मकः अनिट्. अन्ये आत्मना आत्मानम् आत्मनि सांख्येन योगेन पश्यन्ति. अन्ये अन्यत् सर्वनाम अत्र पुल्लिंगम प्रथमा बहुवचनम्. अन्यत् अदर. सांख्येन सांख्य विशेषण अत्र पुल्लिंगम तृतीया एकवचनम्. सम्यक् च साकल्येन च ख्यातं यस्मिन् तत् सांख्यं. योगेन योग पुल्लिंगम तृतीया एकवचनम्. अपरे आत्मना आत्मानम् आत्मनि कर्मयोगेन च पश्यन्ति. अपरे अपर अनदर सर्वनाम अत्र पुल्लिंगम प्रथमा बहुवचनम्. कर्मयोगेन कर्मयोग पुल्लिंगम तृतीया एकवचनम्. कर्मणा योगः इति कर्मयोगः तृतीया तत्पुरुषः. These are well known words by now. Karma yoga. So I am not detailing them. Ch avyayam and अन्वयार्थः. केचित् आत्मना आत्मानम् आत्मनि ध्यानेन पश्यन्ति. Some by meditation behold the self in the self by the self. अन्ये आत्मना आत्मानम् आत्मनि सांख्येन योगेन पश्यन्ति. Others by the yoga of knowledge behold the self in the self by the self. अपरे आत्मना आत्मानम् आत्मनि कर्मयोगेन च पश्यन्ति. And still others by the yoga of action behold the self in the self by the self. छंदो विश्लेषणम्. ध्यानेन आत्मनि पश्यन्ति. अष्टाक्षराणि. निपश्यन्ति एतेषां मात्राः एका द्वे द्वे. केचिदात्मानम् आत्मना. अष्टाक्षराणि. नमात्म नमात्म एतेषां मात्राः एका द्वे एका. अन्ये सांख्येन योगेन. अष्टाक्षराणि. न योगे एतेषां मात्राः एका द्वे द्वे. कर्मयोगेन चापरे. अष्टाक्षराणि. न चाप एतेषां मात्राः एका द्वे एका. अस्मिन् त्रयोदशाध्याये चतुर्विंशतितमे श्लोके अनुष्टुप् छन्दः स्वाध्यायः notes of self-study. In the phrase Sankhya Yogena, the word Sankhya is adjectival of Yogena. But in Sankhya Yoga Pruthak Balaha Prabandantena Pandita, Ekamapyasya Samyak Ubyor Vindate Phala.
The word Sankhya Yoga is iterator Dvandva. The components Sankhya and Yoga have equal weightage. From another mention, Jnana Yogena Sankhyanam, Karma Yogena Yoginam, 3.3. One can take it that Sankhya Yoga is a Jnana Yoga. I deciphered the word Karma Yoga as Karmana Yoga, Karma Yoga, Tritiya Tatpurusha. On the whole, one can take it that in this shloka there is mention of three yogic practices: Dhyana Yoga, Sankhya Yoga, that is Jnana Yoga, Karma Yoga, as practiced by Kechit, Anye, Apare. May I suggest that Dhyana Yoga is Bhakti Yoga. Marathi speaking people are uniquely fortunate that they have eminent examples of the three practices. Sant Tukarama, an epitome of Dhyana Yoga, that is Bhakti Yoga. Sant Jnaneshwar, an epitome of Sankhya Yoga, that is Jnana Yoga. Sant Ramdas, an epitome of Karma Yoga. All the three practices lead to Atmana, Atmanam, Atmani Pashyanti, beholding the self, in the self, by the self. Synonym of beholding is realization, self-realization, God realization. The title of Gurudev Ranade's commentary on the Gita is Bhagavad Gita as a philosophy of God realization. Here is the link: https://archive.org details /ind.gov.igNCA.28490. I am going to give this link again in the description box. I think people will like it. The text of this video can be downloaded from my blog post, to which links will be given in the description box. Shubham Astu.